अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो अजो महार्ह स्वाभाव्यो जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः
सत्यधर्मा त्रिविक्रमः अजो महार्हस्वाभाव्यो अजो महार्हस्वाभाव्यो अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्हस्वाभाव्यो अजो महार्हस्वाभाव्यो अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्हस्वाभाव्यो अजो महार्हस्वाभाव्यो अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्हस्वाभाव्यो अजो महार्हस्वाभाव्यो अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः